वन्दे पद्मकरां प्रसन्नवदनाम् सौभाग्यदां भाग्यदां अस्ताभ्याम् अभयप्रदाम् मणिगणैर्नानाविधैर्भूषिता भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेविता पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते भवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरि प्रतीद मह्यम् प्रकृतिम् विकृतिम् विद्याम् सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिका वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणी नमामि कमलां नमाला कामाक्षी क्रोधसंभवा अनुग्रहपरा बुद्धि अनघा हरिवल्लभ अशोका ममृताी नमामि धर्मनिलयां करुणा अंगों का मातरम् पद्मप्रियम् पद्महस्ताम पद्माक्षीम पद्मसुंदरी पद्मा पद्मा पद्मोद्भवां पद्ममुखीम पद्मनाभप्रियां रमां पद्मामालाधरां मेलीम पद्मिनी पद्मगंधीं पुण्यगंधा सुप्रसन्न चन्द्रवदना चन्द्राक्षन्द्रसोदरी चतुर्भुजाम् चन्द्ररूपाम् इन्दिराम् इन्दुशीतलाम् आह्लादजननी पुष्टिम् शिवाम् शिवकरीं सतीं विमलाम् विश्वजननीं तुष्टिम् दारिद्र्यनाशिनीम् ीतिपुष्करिणीं शान्ताम् शुक्लमाल्यां वरां श्रियम् भास्करीं बिल्लनिलयां वरारोहां यशस्विनी वसुन्धरा उदाराङ्गा हरिं हेममालीं धनधान्यकरीं सिद्धिं त्रयसूम्यां शुभप्रदाम् नृपवेश्मगतानन्दाम् వరలక్ష్మీ వసుప్రదా శుభారాం హిరణ్య ప్రా సముద్రతనయాం జం నమాలి మంగళా దీం విష్ణువక్షస్థలస్థిత విష్ణుపత్సాక్షీ నారాయణ సమాశ్రిత్రధ్వంజీ దేవీ सर्वोपद्रववारिणी नवदुर्गां महाकाली ब्रह्मविष्णुशिवात्मिका त्रिकालज्ञानसम्पूर्णां नमामि भुवनेश्वरी लक्ष्मीं क्षीरसमुद्रराजदनयां श्रीरङ्गधाय समस्तदेव वनितां लोकैकदीपाम् कुराम् श्रीमल्मन्दकटाक्षलब्धवि भव ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनी सरसि जा वन्दे मुकुन्दप्रिया मातर् नमामि कमले कमलाय चाक्षी श्रीविष्णुजृत् कमला कमल कोमल गर्भगौरी लक्ष्मी प्रदीदान